Srimate Ramanujaya Namaha. So this is Ayodhya Kandam, chapter 21 of Srimad Valmiki Ramayana. So in this chapter, just a very brief description. So there's a conversation between Sri Rama, Lakshmana and Kausalya. Sri Rama is about to leave for the forest, having been ordered to go into exile by his father Dasharatha Maharaj. And here Lakshmana expresses his unalloyed devotion, dedication to Sri Rama, and also expresses his lot of anger towards Dasharatha. And Kausalya also expresses her very deep distress at the prospect of Rama going into the forest. And Rama responds to both of them, speaking words of unmatchable devotion to Dharma, and saying that no, he has to go into the forest in obedience to the words of his father Maharaj Dasharatha. So that is what is there in this chapter. So now we will do Parayanam of the verses of this chapter. So Hare Krishna. Harihi Om. Srimate Ramanujaya Namaha. अथ एकविंशः सर्गः. तथा तु विलपन्तीं तां कौसल्यां राममातरम् उवाच लक्ष्मणो दीनः तत्कालसदृशं वचः. तथा तु विलपन्तीं तां कौसल्यां राममातरम् उवाच लक्ष्मणो दीनः तत्कालसदृशं वचः. न रोचते ममाप्येतद् आर्ये यद्राघवो वनं त्यक्त्वा राजश्रियं गच्छेत् स्त्रिया वाक्यवशङ्गतः. विपरीतश्च वृद्धश्च विषयैश्च प्रदर्शितः नृपः किमिव न ब्रूयात् चोद्यमानसमन्मथः. नास्यापराधं पश्यामि नापि दोषं तथाविधं येन निर्वास्यते राष्ट्राद् वनवासाय राघवः. न त्वं पश्याम्यहं लोके परोक्षमपि यो नरः स्वमित्रोऽपि निरस्तोऽपि योऽस्य दोषमुदाहरेत्. देवकल्पवृजुं दान्तं रिपूनामपि वत्सलम् अवेक्षमानः को धर्मं त्यजेत् पुत्रम् अकारणात्. तदिदं वचनं राज्ञः पुनर्बाल्यम् उपेयुषः. पुत्रः को हृदये कुर्याद् राजवृत्तम् अनुस्मरन्. यावदेव न जानाति कश्चित् अर्थम् इमं नरः तावदेव मया सार्धम् आत्मस्थं कुरु शासनं. मया पार्श्वे सधनुषा तव गुप्तस्य राघव क समर्थोऽधिकं कर्तुं कृतान्तस्येव तिष्ठतः. निर्मनुष्यामि मां कृत्स्नाम् अयोध्यां मनुजर्षभ करिष्यामि शरैस्तीक्ष्णैर्यदि स्थास्यति विप्रिये. भरतस्याथ पक्ष्यो वा यो वास्य हितमिच्छति सर्वानेतान् वदिष्यामि मृदुर्हि परिभूयते. प्रोत्साहितोऽयं कैकेय्या स दुष्टो यदि नः पिता अमित्रभूतो निस्सङ्गं वध्यतामपि. गुरोरप्यवलिप्तस्य कार्याकार्यमजानतः उत्पथं प्रतिपन्नस्य कार्यं भवति शासनं. बलमेष किमाश्रित्य हेतुं वा पुरुषर्षभ दातुमिच्छति कैकेय्ये राज्यं स्थितमिदं तव. त्वया चैव मया चैव कृत्या वैरम् अनुत्तमं कास्य शक्तिश्रियं दातुं भरतायारिशासन. अनुरक्तोऽस्मि भावेन भ्रातरं देवि तत्त्वतः सत्येन धनुषा चैव दत्तेनेष्टेन ते शपे. दीप्तमग्निमरण्यं वा यदि राम प्रवेक्ष्यति प्रविष्टं तत्र मां देवी त्वं पूर्वम् अवधारय. हरामि वीर्यात् दुःखन्ते तमसूर्य इवोदितः. देवी पश्यतु मे वीर्यं राघवश्चैव पश्यतु. एतत्तु वचनं श्रुत्वा लक्ष्मणस्य महात्मनः उवाच रामं कौसल्या रुदन्ती शोकलालसा. भ्रातुस्ते वर्तः पुत्र लक्ष्मणस्य श्रुतं त्वया यद्दत्रानन्तरं कार्यं कुरुष्व यदि रोचते. न चाधर्म्यं वच श्रुत्वा सपत्न्या मम भाषितं
विहाय शोकसन्तप्तां गन्तुम् अर्हसि मामितः। धर्मज्ञ यदि धर्मिष्ठो धर्मं चरितुम् इच्छसि शुश्रूष माम् इहस्थस्त्वं चर धर्ममनुत्तमं। शुश्रूषुर्जननीं पुत्र स्वगृहे नियतो वसन् परेण तपसा युक्तः काश्यपस्त्रिदिवं गतः। यथैव राजा पूज्यस्ते गौरवेण तथास्म्यहं त्वां नाहम् अनुजानामि न गन्तव्यमितो वनं। त्वद्वियोगान्न न मे कार्यं जीवितेन सुखेन वा त्वया सह मम श्रेयस्तृणानाम् अपि भक्षणं। यदि त्वं यास्यसि वनं त्यक्त्वा मां शोकलालसाम् अहं प्रायम् इहाशिष्ये न हि शक्ष्यामि जीवितुं। ततस्त्वं प्राप्स्यसे पुत्र निर्यं लोकविश्रुतं ब्रह्महत्याम् इवाधर्मात् समुद्रसरितां पतिः। विलपन्तीं तथा दीनां कौसल्यां जननीं ततः उवाच रामो धर्मात्मा वचनं धर्मसंहितं। नास्ति शक्ति पितुर्वाक्यं समतिक्रमितुं मम प्रसादे त्वां शिरसा गन्तुमिच्छाम्यहं वनं। ऋषिना च पितुर्वाक्यं कुर्वता व्रतचारिणा गौरहता जानता धर्मं कण्डुनापि विपश्चिता। अस्माकं च कुले पूर्वं सागरस्याज्ञया पितुः खनद्भिः सागरैर्भूमिम् अवाप्त सुमहान् वदः। जामदग्नेन रामेण रेणुका जननी स्वयं कृता परशुनारण्ये पितुर्वचनकारिणा। एतैरन्यैश्च बहुभिः देवी देवसमैकृतं पितुर्वचनम् अक्लीबं करिष्यामि पितुर्हितं। न खल्वेतन्मयैकेन क्रियते पितृशासनम् एतैरपि कृतं देवी ये मया तव कीर्तिताः। नाहं धर्मम् अपूर्वन्ते प्रतिकूलं प्रवर्तये पूर्वैरयम् अभिप्रेतो गतो मार्गोऽनुगम्यते। तदेतत्तु मया कार्यं क्रियते भुवि नान्यथा पितुर्हि वचनं कुर्वन् न कश्चिन्नाम हीयते। तामेवम् उक्त्वा जननीं स लक्ष्मणं पुनरब्रवीत् वाक्यं वाक्यविदां श्रेष्ठ सर्वधनुष्मतां। तव लक्ष्मण जानामि मयि स्नेहम् अनुत्तमं विक्रमं चैव सत्वं च तेजश्च सुदुरासदं। मम मातुर्महद्दुःखम् अतुलं शुभलक्षण अभिप्रायम् अविज्ञाय सत्यस्य च शमस्य च। धर्मो हि परमो लोके धर्मे सत्यं प्रतिष्ठितं धर्मसंश्रितम् एतत् च पितुर्वचनमुत्तमं। संश्रुत्य च पितुर्वाक्यं मातुर्वा ब्राह्मणस्य वा न कर्तव्यं वृथा वीर धर्ममाश्रित्य तिष्ठता। सोऽहं न शक्ष्यामि पितुर्नियोगम् अतिवर्तितुं पितुर्हि वचनाद्वीर कैकेय्याहं प्रचोदितः। तदेतां विसृजानार्यां क्षत्रधर्माश्रितां मतिं धर्ममाश्रयमातैक्ष्ण्यं मद्बुद्धिरनुगम्यतां। तम् एवमुक्त्वा सौहार्दात् भ्रातरं लक्ष्मणाग्रजः उवाच भूय कौसल्यां प्राञ्जलिः शिरसानतः। अनुमन्यस्य मां देवी गमिष्यन्तमितो वनं शापितासि मम प्राणैः कुरुस्वस्त्ययनानि मे। तीर्णप्रतिज्ञश्च वनात् पुनरेष्याम्यहं पुरीं यातिर्विवराजर्षिः पुरा हित्वा पुनर्दिवं। शोकसन्धार्यतान्मात हृदये साधु मा शुचः वनवासादिहैष्यामि पुनः कृत्वा पितुर्वचः। त्वया मया च वैदेह्या लक्ष्मणेन सुमित्रया पितुर्नियोगे स्थातव्यम् एष धर्मसनातनः। अम्ब संहृत्य संभारान् दुःखं हृदि निगृह्य च वनवासकृता बुद्धिः मम धर्म्यानुवर्त्यताम्। एतद्वचस्तस्य निशम्य माता सुधर्म्यम् अव्यग्रम् अविक्लबं च मृतेव संज्ञां प्रतिलभ्य देवी समीक्ष्य रामं पुनरित्युवाच। यथैव ते पुत्रपिता तथाहं गुरुस्वधर्मेण सुहृत्तया च न त्वानुजानामि न मां विहाय सुदुःखितामर्हसि गन्तुमेवं। किं जीवितेनेह विना त्वया मे लोकेन वा किं स्वधया मृतेन श्रेयो मुहूर्तं तव सन्निधानं ममेह कृत्स्नादपि जीवलोकात्। नरैरिवोल्वकाभिरपोह्यमानो महागजोध्वानम्
अनुप्रविष्टः भूय प्रज्ज्वाल विलापमेवं निशम्य रामः करुणं जनन्याः स मातरं चैव विसंज्ञकल्पा मार्तं च सौमित्रिम् अभिप्रतप्तं धर्मे स्थितो धर्म्यम् उवाच वाक्यं यथा स एवार्हति तत्र वक्तुम् अहं हि ते लक्ष्मण नित्यमेव जानामि भक्तिं च पराक्रमं च मम त्वभिप्रायम् असन्निरीक्ष्य मात्रा सहाभ्यर्दसि मां सुदुःखं धर्मार्थकामा खलु तात लोके समीक्षिता धर्मफलोदयेषु ते तत्र सर्वे स्युरसंशयं मे भार्येव वश्याभिमता सुपुत्राः यस्मिन् सु सर्वे स्युरसन्निविष्टा धर्मो यतस्याद् तदुपक्रमेत द्वेष्यो भवस्यर्थपरो हि लोके कामात्मता खल्वपि न प्रशस्ता गुरुश्च राजा च पिता च वृद्धः क्रोधात् प्रहर्षात् यदि वापि कामात् यद्व्यादीक्षेत् कार्यमवेक्ष्य धर्मं कस्तन्न कुर्यात् अनृशंसवृत्तिः स वै न शक्नोमि पितुः प्रतिज्ञाम् इमां कर्तुं सकलां यथावत् स ह्यावयोस्तात गुरुर्नियोगे देव्याश भर्ता स गतिः स धर्मः तस्मिन् पुनर्जीवति धर्मराजे विशेषतस्वे पथि वर्तमाने देवी मया सार्धमितोपगच्छेत् कथं स्विदन्या विधवेव नारी सामानुमन्यस्व वनं व्रजन्तं कुरुष्वन स्वस्त्येनानि देवी यथा समाप्ते पुनराव्रजेयं यथा हि सत्येन पुनर्ययातिः यशो ह्यहं केवलराजकारणान् न पृष्ठतः कर्तुमलं महोदयम् अदीर्घकाले न तु देवि जीवते वृणे वरामद्य महीमधर्मतः प्रसादयन् नरवृषभः स मातरं पराक्रमाज्जिगम् इषुरेव दण्डकान् अथानुजं भृशम् अनुशास्य दर्शनं चकारतां हृदि जननीं प्रदक्षिणं प्रसादयन् नरवृषभः स मातरं पराक्रमाज्जिगमिषुरेव दण्डकान् अथानुजं भृशम् अनुशास्य दर्शनं चकारतां हृदि जननीं प्रदक्षिणम् हरिः ओम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे 21 सर्गः। सर्वं श्रीकृष्णार्पणमस्तु।